इन्दुकिरीटा तुङ्गकुचा नयना द्वययुक्ता स्मेरं मुखे भरदाङ्कुशपाशा भीतिकरा प्रपदे भुवनेशिं भूर्भुवस्व जगदम्बा चरणारविन्दद्वारे ध्यानपुष्पं समर्पयामि। ॐ नमश्चण्डिकायै। ॐ शीर्वाच चण्डिकाय दिव्याहते तत्र महासुरेन्द्रे चन्द्रः सुरापन्नि पुरोगमास्तम् कत्याय निमितोष्टपुरेष्टलाभात् विकासि वक्राब्ज विकासितासाय नमः चण्डिकाय। देवी प्रवरणार्ति हरे प्रसीद प्रसीद मातर् जगदाखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य स्वाहाय नमः चण्डिकाय। आधारभूता जगतस्त्वमेका महीस्वरूपेण यतः स्थितासि अपां स्वरूपा स्थितया त्वयेता ताप्यायते कृष्ण मालाङ्घ्यभिः। स्वाहाय नमः चण्डिकाय। त्वं वैष्णवी सजति रणं विश्वास्य वेदं परमासि मायां सम्मोहितं देवी समस्तमेतत् त्वं मयि प्रसन्ना भुवि। स्वाहाय नमः चण्डिकाय। त्वं विद्या समस्ता स्तपदे विभेदः स्त्रियः समस्तः सकला जगत्सु त्वयैकया पूरितमाम्बयैतत् काते स्तुतिस्ताभ्यपरा परोक्तिः। स्वाहाय नमः चण्डिकाय। सर्वभूताय देवी स्वर्गमुक्ते प्रदायिनी तं स्तुतां स्तुत एकावा भवन्तु परमुक्तयः। स्वाहाय नमः चण्डिकाय। ॐ सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणी नमोऽस्तु ते। स्वाहाय नमः चण्डिकाय। ॐ कलाकष्टादिरूपेण परिणामप्रदायिनी।